सुगंच च सुगगो सुगंच मे मे च सुगगो सुगंच मे सुगमिति सुगम च मे मे च मे शयनगो शयनम मे च मे शयनम मे शयनगो शयनम मे शयनं च शयनम मे मे शयनं च शयनं च शयनगो शयनं च मे मे च शयनगो शयनं च मे लक्ष्मी हृदय सरसि जे भूत ăn xả em nhận lấy cái